खें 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 ओ श्री मैं क्लीं ग्लौ गंग गणपत नम वरवरदसर्वजनमे वशमान स्वाहा ओम ऐं श्रीं श्रीमात्रेय नम शिवशक्त्ये नम ऊ नम शिवाय ओं गौ गौ श्री गुरुभ्यो गुभ मुगिचर्लवेणुगोपालदत्ताेय स्वामी नम ओं शाम अम शई श्राम धूम त्रम गं ओम नम शिवाय वेणुदत्ता नम ओम ऐंद द्रौ ब्रह्म श्री ओम दत्लक्ष्मीदेव्य नम ओं रीम राीम राष्णुशक्त नम ओं द्रम दत्तात्रेय नम ओं श्रीमात्रे नम ओं कमलालश्रीमेरचक्रवा नम ओं श्रीमात्रेय नम ओं नम शिवाय ओम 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 ओं द्रम दत्तात्रेय नम ॐ द्रां दत्तात्रेयाय नमः ॐ द्रां श्रीदत्तात्रेयमालामन्त्रम् अस्य श्री दत्तात्रेयमालामहामन्त्रस्य सदाधिवरुषि अनुष्टुप्छन्दः श्रीदत्तात्रेयो देवता ओमिति बीजं स्वाहेति शक्तिः द्राणिति कीलकम् दे दत्ता श्रेय प्रसाद हि च दे काशी कोल्हा महापुरिसह्यकेषु महापाजपा प्रास्यते च अंगोंम यः दत्तात्रेय स्मरणा त्यागी भोगी दिव्य योगी दयालुः काशी कोलघामाहुरी सय्यकेशु नात्वा जप्वा प्राज्यते चान्वधं यः दत्तात्रेय स्मरणात् मत्तुगामी त्यागी भोगी दिव्ययोगी दयालु अधमंत्रः प्रदा सच्चिदाननत्म बाोन्मताचवेश महायोगने अवूताय अनसूयानंदवर्धनाय अत्रिपुत्रा सर्वकाम ओम भवंध विमोचनाय आम साध्य सर्वविभूतिदाय क्रों साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्रयवशीकरणाय सौः सर्वमनक्षोभनाय ह्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविनी वषट् वशीकुरु वशीकुरु वौषट् आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्छाटय उच्छाटय थ स्तम्भय स्तम्भय खे खे मारय मारय नमः सम्पन्नाय सम्पन्नाय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रहान् निवारय निवारय व्याधीन्ना विनाशय विनाशय दुःखं हरय हरय दारिद्र्यं विद्रावय विद्रावय मम चित्तं सन्तोषय सन्तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपिणे सर्वतन्त्रस्वरूपाय सर्वपल्लवरूपिणे ॐ नमो महासिद्धाय स्वाहा इति श्रीदत्तात्रेयमालामन्त्रः सम्पूर्णम् ॐ द्रां दत्तात्रेयाय नमः ॐ द्रां दत्तात्रेयाय नमः ॐ द्रां दत्तात्रेयाय नमः श्रीदत्तात्रेयमन्त्रात्मकश्लोकाः अनसूयात्रिसंभूतो दत्तात्रेयो दिगंबर मतुगामी स्वभक्तानां मुद्दर्ता भव संकटा दरिद्र विप्रगेहेय शाखं भुक्तो त्वम श्रियं ददो श्री दत्तदेव सदारिद्र्या श्री प्रदोवतु दूरी कृत्य पिशाचातिं जीवय्वा मृत स्रुसुत योदीषद पा स नुद्धि दीवयास भत्म मृत सच्चा मृत मृत्युहा मृत्युंजय स योगींद्र सौभाग्य मे प्रयचत अत्रेरात्मा अत्रेरात्मेन यो मुक्तो अत्रे अत्रे भगवान् दत्तात्रेयं तमीशानं नमामि ऋणमुक्तये जपे श्लोकमिमं देव पितृषि पुन् पुन् ऋणापहं सो परं ब्रह्मादिगच्छति अत्रिपुत्रो महातेजो दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापै प्रमुच्यते नमस्ते भगवन्देव जगत्प्रभो सर्वभाधाप्रशमनं कुरु शान्तिं प्रयच्छ मे अनसूयासुतश्रीश जनपा श्रीश जनपातकनाशना दिगम्बर नमो नित्यं तुभ्यं मे वरदो भव श्रीविष्णोरवतारोऽयं दत्तात्रेयो दिगम्बरः मालाकमण्डलूत्सूलमशूलडमरुशङ्खचक्रदृक् नमस्ते शारदादेवी सरस्वतीमतिप्रदे सवसत्वं मम जिह्वाग्रे सर्वविद्याप्रदाभवान् दत्तात्रेयं प्रपद्ये शरणमनुदिनं दीनबन्धुं दीन मुकुन्दं नैर्गुण्ये सन्निविष्टं भजि परमपदं बोधयन्तं मुनीनां भस्माभ्यङ्गं जटाभि दिखटम दिव्यूपम सह्याद्रौ निचवा प्रमुदितमल सद्गु श्री वासुदेवानंद सरस्वती विरजितम श्री दत्तात्रेय मंत्रात्मक श्लोक श्लोका समाप्ता दत्तात्रेयाय नमः ओम द्रां दत्तात्रेयाय नमः ओम द्रां दत्तात्रेयाय नमः ओम द्रां दत्तात्रेयाय नमः ओम द्रां दत्तात्रेयाय नमः श्री दत्त षोडशी षोडश सच्चिदानंद सद्गुरु दत्तं भज भज भक्त सचिदानन्दं सद्गुरुदत्तं भज भज भक्ता षोडस अवताररूपा दत्तं भज रे भक्ता सच्चिदानन्द सद्गुरुदत्तं भज भज भक्ता ोडसावताररूपा दत्तं भज रे भक्ता सचिदानन्द सद्गुरुदत्तं भज भज भक्ता छोड़चामदारूपदत् बज्रे भक्त महिषपुरवास श्रीकालाग्निशमन दत्तुरुराम तो वा योगिराज वल्लभम बेगूरुन नगर स्थित स्थितदत्तिराज अनतपुर स्थित ज्ञानसगर प्रदत्त विजयवादाविलसितं श्यामकमललोचनं मचिलीपट्टना संस्थितं अत्रिवरदराजं जयलक्ष्मीपुरे संस्करहीनशिवरूपं मद्रासुनगरसंवासंवादिगुरुनामकं ऋषिकेशते दराजं श्रीदिगम्बरदत्तम् आगिवीडुतं विगाम्बरावधूतदत्तम् नूलि वीडुपट्टणे देवदेवावतारं भाग्यनगरस्थितं दत्तावधूतं भज गण्डिगुण्टजनपदे दत्तदिगम्बरदेवं कुचिन्नगरे स्थितं सिद्धराजनामकं मायामुक्तावधूतमक्षरापाके लीलाविशम्बरं सुरन्नगरे भज दत्त दत्कर पूर्वसमुद्रतीरे दत्रारम सच्चिदानंदसदत् भज भज भक्ता ठोड़शाव रे भक्ताज रे भक्ता भज रे भक्ता ఈ శ్రీ దత్తషోడీ సమస్త సుఖినోకామస్త సుఖినోకా సమస్త సుఖినో శాంత శాంత శాంతి స్వస్తి